वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला कृते सर्वेभ्यः सर्वाभ्यः स्वागतं सुस्वागतं च व्याहरामि। इदं प्रथमं पत्रं भवति। विषयः भवति लघुशब्देन्दुशेखरस्य परिभाषा प्रकरणम्। अद्य आदेः परस्य अनेकाल्सित्सर्वस्य इति परिभाषासूत्रद्वयम् आधृत्य विचारः समुपस्थाप्यते। आदेः परस्य इति परिभाषा सूत्रं भवति। आदौ के मुख्यांशाः भवन्ति अस्य पाठस्य इत्यस्मिन् विषये विचारः उपस्थाप्यते। आदेः परस्य इति सूत्रस्य व्याख्यानम् अलोन्तस्य इत्यस्य अपवादभूतम् आदेः परस्य इति सूत्रम् आदेः परस्य इति सूत्रस्य उदाहरणम् एवंच यत् इत्यं सूत्रमस्ति अनेकाल्सित्सर्वस्य इति तस्य सूत्रस्य व्याख्यानं सिद्ग्रहणं व्यर्थम् इति शंका तस्याः शंकायाः समाधानं च सिद्ग्रहणस्य परिभाषा ज्ञापकत्वम् अनेकालिति आदेः परस्य अलोन्तस्य इत्यस्य च अपवादः इति विचारः। एते मुख्याः अंशाः सन्ति। आदौ आदेः परस्य इति सूत्रविषये चर्चा करिष्यते। आदेः परस्य इति परिभाषासूत्रं यत्र प्रयोगानां शब्दानां वा साधने जटिलत्वं वैषम्यं वा प्रतीयते तत्र परिभाषाणां कार्यम् अस्ति। यत्तत्र परिभाषा उपकरोति नियमयति च दोषान्निर्वार्य व्यवस्थाकरणम् एव परिभाषासूत्रस्य मुख्यं कार्यम्। शब्दसाधनिकायां समापतितदोषनिवारणपूर्वकं विध्यादिसूत्राणां लक्ष्यभ्रष्टत्वं वारयति परिभाषा। सूत्रमिदं तस्मादित्युत्तरस्य इत्यस्य शेषभूतम्। तस्मादित्युत्तरस्य इति सूत्रं परस्य कार्यं भवति इति नियमयति। आदेः परस्य इति सूत्रेण परस्य विधीयमानं कार्यम् आदेः अलः स्थाने भवति इति नियम्यते। अस्य सूत्रस्य अर्थविचारः भवति। इदं सूत्रं द्विपदात्मकम्। आदेः इति षष्ट्यन्तं पदं परस्य इत्यपि षष्ट्यन्तं पदं। षष्ठीस्थाने योगा इति सूत्रात् षष्ठीपदम् अनुवर्तते। अलोन्तस्य इति सूत्रात् अलः इत्यनुवर्तते। परस्य स्थाने यत् कार्यं तत् षष्ठीनिर्दिष्टस्य आदेः अलः स्थाने बोध्यम् इति सूत्रार्थः सम्पन्नः। परस्य इत्यत्र षष्ठीविभक्तेः अनिर्धारितार्थकतया स्थाने इत्यस्य उपस्थितिः अथवा स्थाने इत्यस्य मंडूकप्लुत्या अनुवृत्ति भवति।
मंडूकप्लुत्यानां यदा एकस्मात् सूत्रात् अपरस्य सूत्रस्य दूरत्वम् अस्ति तत्र यथा मंडूकः उपप्लवते तथैव एकस्मात् सूत्रात् तत्र मंडूकप्लुति न्यायेन अपरस्य पदस्य अनुवृत्तिः भवति। अलः इति पदस्य अनुवर्तनं भवति इति अस्माभिः विचारितं, परन्तु अस्य अनुवर्तनस्य किं फलम् इत्यस्मिन् विषयेपि विचारः कर्तव्यः। अलोन्तस्य इति सूत्रात् अनुवृत्तस्य अन्त्यपदस्य ङिच्च इति सम्बध्यते, अतः तत्सम्बन्धात् अत्रापि सूत्रे सम्बध्यते। तथा च परस्य यत् कार्यं तत् अन्त्यस्य आदेशश्च उभयत्र बोध भवति। एवं च द्विर्गता आपो यत्र तद्द्वीपम् इत्यत्र द्वि युक्त आप इति स्थिते द्यन्त रूपसर्गेभ्यो अप इति सूत्रेण अन्त्यस्य आदेशः अर्थात आप समुदायस्य इत्वादेशः प्राप्नोति। अतः अलपदम् अनुवर्त्य आदेः अलः स्थाने इत्यर्थः करणीयः। तथा च आप समुदायस्य अलरूपत्वाभावात् इत्वं न स्यात्। एवं च आपः आदिभूतस्य अलः नाम वर्णस्य आकारस्य स्थाने इत्वादेशो भवति। इत्थ द्वीपम् इति रूपं निष्पन्नं भवति। अनेन अन्त्यपदस्य असम्बन्धः सूचितः। नित्यं गितः इत्यत्र अस्याः परिभाषायाः प्रवृत्तिः न भवति। आदेः परस्य इति सूत्रे परशब्दः आवर्तते। आवर्तितस्य षष्ट्यन्तस्य परशब्दस्य तृतीयया विपरिणम्यते। तथा च परबाधकशब्देन यत्र परस्य कार्यं तत्रैव अनया परिभाषया आदेः इत्यस्य उपस्थितिः स्यात्। तेन भवाम इत्यादौ नित्यं गितः इति सूत्रेण आदेः लोपो न भवति। नित्यं गितः इति सूत्रेण धातोः विहितस्य ङित् उत्तमस्य सकारान्तस्य नित्यं लोप विधीयते। अत्र नित्यं गितः इत्यस्य विकरणस्य सवादेः व्यवधाने प्रवृत्त्यर्थं धातोः परस्य एतादृशः अर्थः न कृतः, परन्तु धातोः विहितः इत्यर्थः अस्माभिः स्वीक्रियते। तेन विहितपञ्चम्या आश्रयणेन परबोधकशब्देन अर्थात परपदम् उचार्य कार्यविधानाभावात् भवामि भवाव इत्यादौ आदेः लोपो न भवति, परन्तु अलोन्तस्य इति परिभाषया अन्त्यस्य सकारस्य लोप विधीयते। अतएव नित्यं गितः इत्यत्र आदेः परस्य इति सूत्रस्य प्रवृत्तिः नैव भवति। यदि प्रवृत्तिः स्यात् तर्हि भवामि भवाव इति रूपं न सिद्ध्येत। आदेः परस्य इति सूत्रम् अलोन्तस्य इति सूत्रस्य
अपवादभूतं भवति। अलोन्तस्य इत्यनेन अन्त्यस्य आदेशत्वे प्राप्ते तत् अपवादभूतम् इदं सूत्रं निरवकाशविधिः अपवादः। यदि सर्वत्र अन्त्यस्य अलः स्थाने आदेशो भवति तर्हि आदेः परस्य इति सूत्रं व्यर्थं स्यात्। अस्य सूत्रस्य किमपि प्रयोजनं नास्ति। एवं च अस्य सूत्रस्य प्रवृत्तिस्थलम् अपि न वर्तते। अतएव निरवकाशविधित्वात् अपवादो अयम्। ङिच्च इति सूत्रस्य उदाहरणं भवति उदः स्तास्तम्भोः पूर्वस्य इति। अत्र सूत्रेण उत् उपसर्गात् परयोः स्थास्तम्भोः पूर्वसवर्णः विधीयते। अत्र उदः इति पंचम्यन्तं पदम्। ततः तस्मादित्युत्तरस्य इति परिभाषया पंचम्यन्तात् अव्यवहितस्य उत्तरस्य स्थाने पूर्वसवर्णादेशः प्राप्तः। अर्थात् उदः परस्य स्थास्तम्भोः पूर्वसवर्णादेशः स्यात्। आदौ अलोन्तस्य परिभाषया अन्त्यस्य अलः स्थाने आदेशः प्राप्तः, परन्तु तद् अपवादभूतया आदेः परस्य इति परिभाषया स्थास्तम्भोः आदेः अलः सकारस्य स्थाने पूर्वसवर्णादेशो भवति। तेन अघोष बिबार श्वास महाप्राण विशिष्टस्य सकारस्य स्थाने तादृशे पूर्वसवर्णे अघोष बिबार महाप्राण विशिष्टे थकारादेशे उत्थानम् इति रूपं निष्पन्नं भवति। एतदेव अस्य सूत्रस्य उदाहरणं भवति। अतो भिषः ऐस् इति एकं सूत्रं वर्तते। अत्र सूत्रे आदेः परस्य इति परिभाषायाः प्रवृत्तिः न भवति। अतो भिषैस् इति सूत्रेण अकारान्तात् अङ्गात् भिषः ऐषादेशो भवति। यथा रामेः इति रूपं सिद्ध्यति, नरेः इति रूपं सिद्ध्यति। अत्र तृतीयाविभक्तौ बहुवचने भिषः इत्यस्य स्थाने ऐषादेशो विधीयते। भिषः इति षष्ट्यन्तं पदं भवति। अत्र आदेः परस्य इति परिभाषया आदेः अलः नाम भकारस्य स्थाने ऐषादेशः प्राप्नोति। एवं च अनेकाल्सित् सर्वस्य इति परिभाषया भिषय भिषः समुदाय स्थाने ऐषादेशः प्राप्नोति। परन्तु विप्रतिषेधे परं कार्यम् इति नियमेन परत्वात् अनेकाल सूत्रेण आदेः परस्य इत्यस्य बाधात् सर्वादेशः सिद्धः। आदेः परस्य इति सूत्रं पूर्वं भवति, अनेकाल्सित् सर्वस्य इति सूत्रं परं भवति। अतएव यत्र तुल्यबलो विरोधः भवति तत्र विप्रतिषेधे परं कार्यम् इति सूत्रं तत्र गत्वा नियमयति यत् परकार्यं भवति। परकार्यस्य बलवत्वात् अर्थात् अनेकाल सित् सर्वस्य इति सूत्रस्य परत्वात् बलवत्वम् अस्ति। अतएव आदेः परस्य इति सूत्रं
अनेकाल इति सूत्रम बाधते। अतएव अनेकाल सित सर्वस्य इति सूत्रेण भिषः समुदायस्य स्थाने ऐसादेशः सिद्धः। अतः अतो भिष ऐसित्यत्र आदेः परस्य इति परिभाषा नोपतिष्ठते। आदेः परस्य इति सूत्रस्य यः निष्कर्षः अधुना तदुपस्थाप्यते। आदेः परस्य इति परिभाषा सूत्रम् अलोन्तस्य सूत्रात् अलः इति पदम् अनुवर्तते। आदेः अलः स्थाने आदेशः इत्यर्थः निष्पन्नः भवति। अत्र अलोन्तस्य इति सूत्रस्य अन्त्यपदस्य सम्बन्धो नास्ति। आदेः परस्य इति सूत्रस्य परशब्दस्य आवृत्तिः भवति। परबोधक शब्देन यत्र परस्य कार्यं तत्रैव इयं परिभाषा उपतिष्ठते। अतएव भवाम भवाव इति नित्यं गितः इति सूत्रेण लोपो न भवति। आदेः परस्य इति सूत्रम् अलोन्तस्य इति सूत्रस्य अपवादः। आदेः परस्य इति सूत्रं तस्मादितु तरस्य इति सूत्रस्य शेषभूतम्। अतो भिषः ऐसित्यत्र आदेः परस्य इति परिभाषा नोपतिष्ठते। अधुना यत् द्वितीयं सूत्रम् अस्ति अद्य आलोच्य विषयः तथा अनेकाल्सिति सर्वस्य अनेकाल्सिति सर्वस्य इति सूत्रम् आधृत्य विचारः उपस्थाप्यते। अनेकाल्सिति सर्वस्य इति परिभाषा सूत्रम् आदेश विषये नियमः क्रियते। व्याकरणशास्त्रे द्विविधः आदेशः प्राप्यते। यथा एकालादेशस्य आदेशः अपरश्च भवति अनेकालादेशः, अर्थात एक वर्ण विशिष्टादेशः एकाधिक वर्ण विशिष्टादेशश्च। यदा अंगस्य आदिस्थाने केनापि सूत्रेण आदेशो विधीयते एवंच स्पष्टतया स्थाने निर्देशः पाणिनिना न कृतः, अर्थात अंतिम वर्णे आदि वर्णे अथवा संपूर्णस्य स्थाने इति अनियमो दृश्यते, तदा एतत् सूत्रं तत्र गत्वा नियमयति। अतः अनियमे नियमकारिणी परिभाषा इति उच्यते। आदेश विषये स्थानिनः अंश निर्धारणाय पाणिनिना सूत्रत्रयं प्रणीतम्। तज्जथा अलोन्तस्य इति एकं सूत्रं, ङिच्च इति द्वितीयं सूत्रं, अनेकाल्सित् सर्वस्य इति तृतीयं सूत्रं। सामान्यतया यदा स्थानी एकाल विशिष्टो भवति तदा अलोन्तस्य इति सूत्रेण अन्त्यस्य स्थाने आदेशो भवति। यदा ङिदादेशः एकाल विशिष्टो भवत् अनेकाल विशिष्टो वा भवतु तदा अन्त्यस्य अलः स्थाने आदेशः स्यात् ङिच्च इति सूत्रेण। यदा ङिदादेशं विहाय अनेकालादेशः तदा अनेकाल्सित् सर्वस्य इति सूत्रेण संपूर्णस्य स्थाने आदेशो भवति। अधुना सूत्रार्थः विचार्यते। अत्र सूत्रे पदद्वयम् अस्ति। अनेकाल्सित् इति प्रथमान्तं पदं, सर्वस्य इति षष्ट्यन्तं पदं। न एकः अनेकः। अत्र नय तत्पुरुष समासः। अनेको अल् यस्य
सः अनेकात्। अत्र बहुव्रीहि समास अनेकमन्य पदार्थ इति सूत्रेण बहुव्रीहि समासो विधीयते। अथवा अत्र कर्मधारय समासोऽपि भवितुम् अर्हति। यथा एकश्चासौ अल् एकाल, न एकाल अनेकाल। सकारः इत यस्य स सित्, अत्रापि बहुव्रीहि समास। अनेकाल च सित् च, तयोः समाहार द्वंद्व समासे अनेकाल सित् इति, समाहार द्वंद्व समासे एकवचनं भवति। इतरतर द्वंद्वे तु द्विवचनम् अथवा बहुवचनम्। अतएव अत्र समाहार द्वंद्व। तथा च अनेकालादेशः सिदादेशश्च संपूर्णस्य स्थानिनः स्थाने स्यात् इति सूत्रार्थः सम्पन्नः। अस्य सूत्रस्य उदाहरणं भवति अस्तेर्भुः इति। अस् धातुः भू इति आदेशो भवति। अस् धातुः अन्त्यस्य अलः आदेः अथवा संपूर्णस्य स्थाने आदेशो भवति इति अनेकाल इति सूत्रेण नियमः कृतः। अतः अस् इति संपूर्णस्य स्थाने भू इति आदेशो विधीयते। अत्र सितः उदाहरणं किम्? अनेकाल इत्यस्य उदाहरणं किम् इति प्रश्नः। अनेकाल इत्यस्य उदाहरणम् अस्माभिः विचारितम् अस्तेः भूः इति। एवं च सितः उदाहरणं भवति इदमः ईस् इति। अत्र इस् इत्यत्र सकारस्य इत्संज्ञा भवति। अतः सित्वात् अनेकाल सित् सर्वस्य इति सूत्रेण इदम् इति समुदायस्य स्थाने ईसादेशो विधीयते। तेन इतः इति रूपं निष्पन्नं भवति। अनेकाल सित् सर्वस्य इति सूत्रे सित् ग्रहणं व्यर्थम् इति शंका आयाति। अत्र सूत्रे अनेकाल ग्रहणं सिद् ग्रहणं च इति उभयविधस्य ग्रहणं पाणिनिना कृतम्। ईस् इत्यत्र ईकार उच्चारण सामर्थ्यात् लोके इसी वर्तमानस्य अनेकाल्त्वस्य बोधो भवति। यदि सकारस्य इत्संज्ञा विधीयते ततः तस्य लोपः इति लोपे प्राप्ते अनेकाल्त्वं नास्ति। तथापि सांप्रतिकाभावे भूतपूर्वगति न्यायेन च आरोपात् सर्वादेशत्वं सिद्धं भवति। अतः सूत्रे सित् ग्रहणं व्यर्थम् इति शंका जागर्ति। अस्याः शंकायाः समाधानं नागेशेन विहितम्। यदि इदमः इस् इति सूत्रे ईस् इत्यत्र सकारस्य उच्चारणं न स्यात् तर्हि विभक्त्या निर्देशे सविभक्तिकः सविसर्गपाठः करणीयः। अर्थात् इदमः इ इति सूत्रं करणीयम्। तेन सविसर्गपाठे लाघवं न भवति। द्वितीयं कारणं भवति सकारस्य यदि उच्चारणम् अस्माभिः न करिष्यते तर्हि
ईकारे प्रत्ययत्व संभावना न स्यात् तद्वारणाय सकारोच्चारणं चरितार्थम इति नागेशेन प्रतिपादितम। अर्थात इस ग्रहणम सार्थकम इति। सूत्रे शीत ग्रहणम व्यर्थम इति पुनरपि शंका उत्थापिता। यथा ङेर् यः इति सूत्रे सानुबंधकस्य ङे इत्यस्य निर्देशे अलः स्थानित्वं नास्ति। अलः नाम अल्त्व व्याप्य धर्मस्य स्थानित्वं नास्ति इति आशयः। किन्तु ङित्वस्य एव स्थानितावच्छेदकत्वम् अस्ति। तथैव आदेशत्वम् अपि सूत्रोपात्तवृत्ति धर्मस्य एव। तथा च इस्त्वस्य सूत्रोपात्तवृत्ति वृत्तिधर्मतया तस्य अनेकालवृत्तिकत्वं समागतम्। अनेकालवृत्तिधर्मेण इस्त्वेन आदेशरूपस्य इकारस्य सर्वादेशता सिद्धा। अतः सूत्रे इस ग्रहणं व्यर्थम इति पुनरपि शंका उत्थापिता। अत्रार्थे भाष्य प्रमाणम् उपस्थाप्यते। सानुबंधक निर्देशे अलह स्थानित्वं नास्ति इति भो भगो अघ अपूर्वस्य योषि इति सूत्रे भाष्ये प्रतिपादितम्। तत्र भो भग सूत्रे अस्ग्रहणं किमर्थम् इति पतंजलिना शंका उपस्थापिता। एवं च छंदस्सु पयस्सु इत्यत्र यत्वापत्ति दोषः प्रदर्शितः। अर्थात सानुबंधक स्थले सूत्रोपात्त धर्मः एव स्थानितावच्छेदकः। वृक्षस्तत्र इत्यत्र खरवसानयोर्विसर्जन्यः इति सूत्रेण रेफस्य स्थाने विसर्गादेशो जातः, न तु रु इत्यस्य स्थाने विसर्गादेशः। तथा च रेफनिष्ठा स्थानिता अल्त्वव्याप्य धर्म। यतो हि रेफस्य स्थाने विसर्गादेशो भवति। रेफः एकवर्ण विशिष्टः, अतएव अल्त्वव्याप्य धर्मः भवति। किन्तु स्थानिवत्तादेशः अनल विधौ इति सूत्रेण किं भवति न अनल विधौ इति निषेधात् अत्र स्थानिवत भावो न भवति। परन्तु छन्दस्सु पयस्सु इत्यत्र रोहसुपि इति सूत्रेण रोह एव विसर्गः विधीयते। अतः सूत्रोपात्त धर्मस्य ऋत्वस्य अल्त्वव्याप्य धर्मो नास्ति। यतो हि रु इत्यत्र र उ इति अल् द्वयं वर्तते। अतः अनल विधौ इति सूत्रस्य अप्रवृत्त्या स्थानिवत भावेन यत्वापत्तिः स्यात् इति भाष्ये उदाहृतम्। अनुबन्धानाम् एकालत्वम् इति सिद्धान्तपक्षे अनुबन्ध विशिष्टस्य अनेकालत्वं सुपपन्नम्। अतः तद्वृत्ति धर्म आरोपेण बोध्यस्यापि अनेकालत्वं स्वीकरणीयम्। अतः विधौ निर्दिष्टो यः अनेकाल स सर्वस्य इति सूत्रार्थः इति नागेशेन प्रोक्तम्। अर्थात विधिशास्त्रे
निर्दिष्ट वृत्ति अनेकाल वृत्ति जह धर्म तद्धर्मावच्छिन्न विधेयताश्रय सर्वस्य स्थाने भवति इति निष्कर्षः। अत्र विधेयताख्य विषयतयाः अनुबंध विशिष्टे स्वीकारे अनुदित सूत्रस्थ भाष्य विरोध भवति इति प्रश्नः समागच्छति। विधेयताख्य विषयता अनुबंध विशिष्टे स्वीकृता, परंतु अनुदित सूत्रे भाष्ये अप्रत्ययात् इष्टित् इति व्याख्यानावसरे आदेशस्य उदाहरणम् इदमः इसीति पतंजलिना उक्तम्। एतत्तु परस्परं विरुध्यते, यतोहि विधेयता विशिष्टे इसी वर्तते। अतः ईस् इत्यस्य अणुरूपत्वं नास्ति। अणुरूपत्वं कुत्र अस्ति? केवलम् इकारे। सकार विशिष्टे इस् इत्यत्र अणुरूपत्वं नास्ति। तत्र अणुरूपत्वस्य ईकारस्य आदेशता अर्थात विधेयता नास्ति। अतः तत्र भाष्योक्तं दूषण प्रदर्शनम विरुध्यते। अर्थात अनुदित सूत्रे भाष्ये इस् इत्यत्र सवर्ण ग्रहणस्य प्राप्तिर्भवति इति शंका विहिता। अर्थात ईकार ग्रहणेन सवर्णस्य ग्रहणं केवलं न ह्रस्व इकारस्य आदेशः दीर्घादेशः अथवा प्लुत इकारस्यापि आदेशः स्यात् इति पतंजलिना शंका उत्थापिता। तत्र अनुबंध सहितस्य इस् इत्यस्य अणुत्वाभावात् सवर्ण ग्रहणस्य प्राप्तिरेव नास्ति। अतः भाष्यासंगतिः स्यात्। अस्याः शंकायाः समाधानम् इत्थं भवति। उद्देश्यत्व विधेयत्वाभिन्न बोध विषयता अनुबंध विनिर्मुक्तस्य एव भवति। अनुबंध घटित धर्मस्य स्थानितावच्छेदकत्वे आदेशतावच्छेदकत्वेपि स्थानिता विधेयता च अनुबंध रहितस्य गृह्यते। तथा च इस् इत्यत्र अनुबंध रहिते ईकार मात्रे विधेयता वर्तते। तस्य च ईकारस्य अणुरूपत्वात् सवर्ण ग्रहणं प्राप्यते। अतएव भाष्ये या शंका उत्थापिता व भाष्योक्तं दोष प्रदर्शनम् अत्र न विरुध्यते इत्थं नागेशेन समाहितम्। घ्वस्वरेद्ध अभ्यासलोपश्च इत्यत्र शीतग्रहणं चरितार्थम् इति शंका भवति। घ्वस्वरेद्धौ अभ्यासलोपश्च इति सूत्रेण विधीयमानः लोपः कीदृशः भवति? अभावरूपो भवति। लोपः सर्वदा अभावरूपः। तस्य अनेकालत्वाभावात् सर्वादेशत्वं न प्राप्नोति। अतः देहि इत्यादि प्रयोगे समुदायस्य अभ्यासस्य लोपार्थं घोषः इति सूत्रे लोपः इत्यत्र लोपस् इति पाठः अंगीकृतः व्याख्याकारैः। अतः लोपश्च इत्यत्र लोपस् इत्येवं स्वीकृत्य सकारः इत् इति निर्दिश्यते। सित्वात् च सर्वादेशः प्राप्नोति। एतदर्थम् अनेकाल सित्सर्वस्य इति सूत्रे
सिद्ग्रहणं चरितार्थम इति शंका जागर्ति। अत्र समाधानं प्रदत्तं नागेशेन। वस्तुतः घोस्व इति सूत्रे लोपयी इति सूत्रात् लोपपदम् अनुवर्तते, अनुवृत्तैव लोपः सिद्ध्यति। अतः पुनः सूत्रे लोपग्रहण सामर्थ्यात् सर्वादेशार्थं भविष्यति इति सूचयति। अर्थात अत्र सूत्रे लोपपदं वर्तते, लोपयी सूत्रात् पुनरपि लोपपदस्य अनुवर्तनं क्रियते। अत्र अनुवृत्त्या एव यदि लोपः सिद्ध्यति पुनरपि घोषो इति सूत्रे लोपग्रहणं व्यर्थं स्यात्। तो लोपग्रहण सामर्थ्यात् सर्वादेशार्थं भविष्यति इति सूच्यते। अतः अनेकाल सूत्रे सिद्ग्रहणं न व्यर्थं सार्थकम् एव, सिद्ग्रहणस्य प्रयोजनम् अस्ति एव इति आशय। सूत्रे सिद्ग्रहणं नानुबन्धकृतम् अनेकालत्वम् इति परिभाषां ज्ञापयति इति नागेशस्य विचारः। अनुबन्धानाम् उपस्थापक अवयवत्व स्वीकारे अष्टाभ्य औष इदमः इस इत्यादि शास्त्र विहितम् इत्संज्ञक सकारवताम् औषादिशां दिनाम् अनेकालत्वातेव अनेकालसित सर्वस्य इति सूत्रेण सर्वादेशत्वं सिद्ध्यति। अतः तदर्थं कृतं सिद्ग्रहणं व्यर्थम्। सिद्ग्रहणं व्यर्थीभूय नानुबन्धकृतम् अनेकालत्वम् इति परिभाषां ज्ञापयति। अनुबन्धानां लोपे जाते तस्य अनेकालता विचारिता, यथा अवङ्गादेशः। अत्र इत्संज्ञायामपि अवङ् इत्यत्र अव इति अवशिष्यते, स च अनेकाल। परन्तु इस् इत्यत्र सकारस्य इत्संज्ञायाम् इकारः अवशिष्यते, स तु एकाल। अतः इदमः इस् इत्यत्र सर्वादेशार्थं सिद्ग्रहणं विहितम्। अस्याः परिभाषायाः स्वीकारातेव दिवौति इति सूत्रेण विधीयमानः औतादेशः सम्पूर्णस्य दिव् इत्यस्य स्थाने न भवति। यद्यपि औतः तकारः उच्चारणार्थकः, तथापि तस्य इत्संज्ञया लोपेन च अपहारो भवति इति तत्रैव सूत्रे प्रतिपादितम्। अवर्णत्रसौ अनन्यः इति सूत्रेण तृ आदेशो विधीयते। यद्यपि तृ इति अनेकाल, तथापि अनुबन्धस्य रु इत्यस्य इत्संज्ञायां लोपे च तकारः वर्तते। अतः स एकाल जातः। तथा च अनेकाल सित्सर्वस्य इति परिभाषया सर्वादेशः न जातः, परन्तु अलोन्तस्य इति परिभाषया अर्वन् शब्दस्य अन्त्यस्य नकारस्य स्थाने तृ आदेशो विधीयते। अनेकाल सूत्रम् आदेः परस्य इति सूत्रस्य बाधकं भवति। अष्टन् शब्दात् प्रथमा विभक्तौ बहुवचने जस् विभक्तौ अष्टन् जस् इति स्थिते अष्टन् आविभक्तौ इति सूत्रेण आत्वं भवति। एवं च अष्टा अस् इति अवस्थायाम् अष्टाभ्यः औस् इति सूत्रेण कृताकारात् अष्टन् परयोः
जस्सशोः विधीयमानः औषादेशः अलोन्तस्य इति परिभाषया अन्त्यस्य अलः सकारस्य स्थाने प्राप्तः। तस्मात् इति सूत्रस्य शेषभूतेन आदेः परस्य सूत्रेण अपवादत्वात् अलोन्तस्य सूत्रं बाधित्वा जसः आद्यलः अकारस्य स्थाने औषादेशः प्राप्तः। औषादेशस्य सकारस्य इत्संज्ञात्वात् सिदादेशो भवति। तथा च अनेकाल्सित् सर्वस्य इति सूत्रेण जसः समुदायस्य स्थाने औषादेशः प्राप्नोति। अत्र अनेकाल्सित् सर्वस्य इति परसूत्रं भवति। अतः विप्रतिषेधे परं कार्यम् इति सूत्रेण तुल्यबलविरोधे परप्राबल्यात् आदेः परस्य इति सूत्रं बाधित्वा अनेकाल्सित् सर्वस्य सूत्रेण समुदायस्य यशस्थाने औषादेशे अष्टौ इति रूपं निष्पन्नम्। अन्यत्र अन्यत्र लब्धवकाशयोः एकस्मिन् युगपत् प्रवृत्तिः तुल्यबलविरोधः। द्यन्तरूपसर्गेभ्यो अप इत् इत्यत्र आदेः परस्य इति सूत्रस्य अवकाशो अस्ति। अस्तेर्भु इदमः इस् इत्यादौ अनेकाल्सिति सर्वस्य इति सूत्रस्य अवकाशो वर्तते। एवञ्च अष्टाभ्य औषित्यत्र उभयोः सूत्रयोः जुगपत् प्रवृत्तिर्वर्तते। अतः उभयोः तुल्यबलत्वम् अस्ति। अतः अष्टाभ्य औषित्यादौ आदेः परस्य इति एतदपि परत्वात् अनेन बाध्यते इति सिद्धान्तकौमुद्यां लिखितम् अस्ति। इदमेव तात्पर्यं यत्र आदेः परस्य अनेकाल्सित् सर्वस्य इति द्वयोः सूत्रयोः युगपत् प्रवृत्तिर्भवति तत्र अष्टाध्यायी सूत्रक्रमे अनेकाल्सित् सर्वस्य इति सूत्रस्य परत्वात् प्रवृत्तिः भवति, न तु आदेः परस्य इति सूत्रस्य। यत्र अनेकाल् सूत्रस्य प्रवृत्तिविषयो नास्ति तत्र आदेः परस्य इति सूत्रस्य प्राप्तिर्भवति। अनेकाल् सूत्रस्य किं प्रयोजनम् इति विषये विचारः क्रियते। ङित् रूप अनेकाल् विषये अलोन्तस्य इत्यनेन सिद्धौ ङिच्च इति सूत्रं नियमार्थं भवति। एवञ्च ङित् एव अनेकालादेशः अन्त्यस्य इति नियम्यते। तथा च अनेकाल्सित् सर्वस्य इति सूत्रे अनेकाल् ग्रहणं व्यर्थम् इति प्रश्नः उदेति। परन्तु एतन्न समीचीनं भवति। वस्तुतः अतोभिसैषिति सूत्रेण विधीयमानः ऐषादेशः आदेः परस्य इति परिभाषया भिषः आदेः अलः स्थाने स्यात्। सम्पूर्णस्य भिषः स्थाने ऐषादेशः न प्राप्तः। अतः तद्बाधनाय अनेकाल् सूत्रं चरितार्थम्। एवञ्च अतो भिस् ऐस् इत्यादि स्थले अनेकाल् सूत्रेण आदेः परस्य इति सूत्रं परत्वात् बाध्यते इति नागेशेन समाहितम्। अनेकाल् सूत्रम् अलोन्तस्य सूत्रस्य अपवादः। अस्तेर्भु इति सूत्रं वर्तते। अनेन सूत्रेण अस् इत्यस्य भू इति आदिषु भवति। अलोन्तस्य इति परिभाषया अस् इत्यत्र अन्त्यस्य अलः सकारस्य स्थाने भू इति आदेशः प्राप्तः। एवञ्च भू इति आदेशस्य अनेकालत्वात् अनेकाल्सित् सर्वस्य इति परिभाषया सम्पूर्णस्य अस् इत्यस्य स्थाने भू इति आदेशः प्राप्तः। परन्तु अलोन्तस्य इति प्राप्ते सत्येव अनेकाल्सित् इत्यादि सूत्रम् आरभ्यते। अतः येन न प्राप्ते यो विधिः आरभ्यते स तस्य बाधको भवति इति न्यायेन
अनेकाल सूत्रस्य अपवादत्वात् सर्वादेशो भवति। एवं च अनेकाल सूत्रेण अलोन्तस्य इत्यस्य बाधो युज्यते। अनेकाल सित् इति सूत्रन्यासः न युक्तः इति शंका आगच्छति। कश्चित् नारायणगुरुः कथयति यत् अनेकाल्सित् सर्वस्य इति सूत्रस्य स्थाने नानेकाल्सिति सूत्रं करणीयं, परन्तु नागेशः एतन्मतं खण्डयति। यतो हि अनन्तरस्य विधिर्भवति प्रतिषेधो वा इति न्यायेन अव्यवहितपूर्वस्य आदेहे परस्य इत्यस्य एव निषेधः स्यात्, परन्तु व्यवहितत्वात् अलोन्तस्य इति सूत्रस्य निषेधो भवितुं नार्हति। एवं च ङिच्च इति सूत्रस्य निषेधो न स्यात्। अतः एतादृशः न्यासः न समीचीनः। पाणिनिना यथा सूत्रं प्रणीतं तथैव साधु। एवं प्रकारेण सूत्रार्थः विचारितः, तस्य निष्कर्षो भवति परिभाषा सूत्रमिदम् अनेन सूत्रेण आदेश विषये नियमः क्रियते। संपूर्णस्य स्थाने आदेश विधानाय सूत्रमिदं पाणिनिना प्रणीतम्। अनेकालादेशः सिदादेशश्च संपूर्णस्य स्थानिनः स्थाने स्यात् इति सूत्रार्थः। अनेकाल इत्यस्य उदाहरणं भवति अस्तेर्भुः। सीत् इत्यस्य उदाहरणं भवति इदमः ईस्। सीत् इत्यस्य अनेकालत्वात् सर्वादेशस्य सिद्धत्वात् सिद्ग्रहणं व्यर्थम्। एकान्त अनुबन्धः इति पक्षे अनुबन्ध विशिष्टस्य अनेकालत्वं सुपपन्नम्। अनुबन्ध घटित धर्मस्य स्थानितावच्छेदकत्वे आदेशतावच्छेदकत्वेपि स्थानिना विधेयता न अनुबन्धरहितस्य गृह्यते। सूत्रे सिद्ग्रहणं व्यर्थीभूय नानुबन्धकृतम् अनेकालत्वम् इति परिभाषां ज्ञापयति। अनुबन्ध विनिर्मुक्तस्य पदार्थस्य एव उपस्थितिः अनेकाल सूत्रं परत्वात् आदेः परस्य इति सूत्रं बाधते। अतो भिषः ऐसित्यादौ संपूर्णस्य भिषस्थाने ऐसादेशार्थम् अनेकाल सूत्रम् आवश्यकम्। अनेकाल सूत्रम् अलोन्तस्य इत्यस्य अपवादः। एवं प्रकारेण अलोन्तस्य सूत्रस्य अर्थविचारः सम्पन्नः।